संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 11 चित्तभूमी निरोधेन तत्वविचारयोगम. श्री गणेशाय नमः. दक्ष उवाच त्वया प्रोक्तः पुरा विप्र विचारो ब्रह्मणः परः तं कृत्वा योगमाप्नोति त्वद्वदस्य विदितावहं क्रियया शुद्धचित्तो यो नरो ब्रह्मपरायणः सर्वत्र ब्रह्मरूपं युद्विधिना केन पश्यति. मुद्गल उवाच बाह्यान्तरां क्रियां कृत्वा शुद्धचित्तो नरोत्तमः तत्त्वविचारमार्गेण पश्यति ब्रह्मशाश्वतं तत्तेऽहं कथयिष्यामि तत्त्वज्ञानं प्रजापते. आदौ योगिजनानां यत् साधनं योगदायकं पृथ्वी जलं तथा तेजो वायुराकाशमेव यत् पंचभूतमयो देहः प्रकृतिः सा च पंचधा क्रियारूपा महाभागा नानाभेदपरायणा विभज्यात्मानमेवं सा क्रीडति विविधे रता भूतानामेकभावाख्या पंचानां ज्ञानरूपिणी प्रकृतिर्हृदि संस्था सा जीवभावधरा परा तया ज्ञानं भवेत् सर्वं नानाविवेददायकं तदाधारं जगत् सर्वमेकरूपा प्रकीर्तिता तयोर्योगे प्रजानाथ ब्रह्मैवमभिधीयते क्रियाज्ञानस्वरूपाख्यं द्वन्द्वहीनं परात्परं तदेव पंचधा दातं शृणुतदोगदायकं स्थूलं सूक्ष्मं समं चात्म प्रतीतं बिन्दुसंज्ञितं समष्टिव्यष्टिभावेन विविधं ब्रह्म कथ्यते पृथक्त्वेन स्वयं भाति पंचसु पंचभेदतः स्थूलं जागृन्मयं ब्रह्म तदेव द्विविधं मतं ईश्वाख्यं व्यष्टिरूपेण वैश्वानरं समष्टिगम् अंडेषु विविधा रूपा जन्तवो दृष्टिगोचराः जागृद्भावधरा सर्वे विश्वात्मका उदाहृतः तस्य बोधं प्रवक्ष्यामि सुगमार्थप्रकाशकं क्रियात्मकेषु देहेषु क्रियारूपा भवन्ति ते ज्ञानात्मकेषु देहेषु ज्ञानरूपा धरामताः उभयोर्योगभावेन विश्वाख्यास्ते प्रकीर्तिताः बाह्यदेहस्य बोधक्ष वितस्तिर्यादृशी भवेत् तावन्मानेन सर्वेषां ज्ञानदेहो हृदि स्थितः विराट जागृतस्वरूपस्थो वैश्वानर इति स्मृतः व्यापकात्मकदेहेन तिष्ठति विश्वभाविषु तस्यापि द्विविधो देहा क्रियाज्ञानप्रभेदतः तयोर्योगे समाख्यातो वैश्वानरश्च तन्मयः विश्ववैश्वानरयोश्च योगे ब्रह्म प्रकीर्तितं जागृद्भावधरं पूर्णं स्थूलभूतप्रकाशम् एतत्स्थूलस्य तत्त्वं ते कथितं तु समासतः तत्त्वविधिं भिन्नं शृणु योगसमाधिदं जन्ममृत्युयुतं यच्च नानाभावपरायणं त्वं पदाख्यं प्रजानाथ विद्धि तत्सर्वभावगं जन्ममृत्युविहीनं
यदेकरूपं प्रकीर्तितं तत्पदाख्यं च तद्विद्धि परं सर्वात्मधारकं तयोर्योगे भवत्तत्त्वं तदेवासि पदं परं द्वन्द्वभावविहीनं यद् द्वन्द्वरूपप्रकाशकं त्वपदं क्रियया युक्तं ज्ञानाख्यं तत्पदं भवेत् तयोर्योगे भवेद्विश्वं तत्त्वरूपं न संशयः एवं वैश्वानराख्यं त्वं जानीहि तत्त्वसंज्ञितं क्रियाज्ञानसमायोगे तयोः प्रकाशकारकम् अथान्यच्छृणुदक्षत्वं तत्त्वरूपं पुरातनं विश्वाख्या जन्तवः सर्वे नानाभावात्मका बुधैः जन्ममृत्युयुतः प्रोक्तास्तोपदधारका मताः वैश्वानरस्त्वं पदश्चैकरूपाद्व्यापको मतः तयोर्भेदभावे यद्ब्रह्मतत्त्वं प्रकीर्त्यते जागृद्भावधरं पूर्णं स्थूलभावपरायणम् एवं नानाविभागेषु ज्ञातव्यं तत्त्वरूपकं सूक्ष्मादिषु प्रजानाथ ब्रह्मसौख्यप्रदायकम् अथ सूक्ष्मं प्रवक्ष्यामि योगमार्गप्रसिद्धध्ये शुद्धचित्तप्रभावेण तज्ज्ञानं तन्मयं भवेत् बाह्यं स्थूलं विशेषेण जागृदन्मयं परम् आन्तरं स्वप्नभावाख्यं सूक्ष्मं जानीहि मानद प्राणो दशविधा प्रोक्ता सूक्ष्मरूपोऽन्तरे स्थितः तस्मात् सूक्ष्मं मनः प्रोक्तं प्रणातः संव्यवस्थितं तस्मात् सूक्ष्मं च विज्ञानं देहद्वन्द्वज्ञमुत्तमं मनोऽन्तरे स्थितं पूर्णं तदन्तर्न च विद्यते त्रिविधं कोशसंयुक्तं स्वप्नं सूक्ष्मस्वरूपकं सर्वान्तरे स्थितं ब्रह्म द्वन्द्वमायाप्रचालकं क्रियारूपस्तथा देहा सूक्ष्मभूतमया स्मृता सर्वान्तरे समास्थाय कल्पिता भोगकारकः ज्ञानदेहा समाख्यातं सदैकभावधारकः पूर्ववत् सर्वं विज्ञेयं सूक्ष्ममायाप्रकाशकं भिन्नभावधरा सर्वे जन्तवः स्वप्नगाः पराः तैजस्सास्ते मतः शास्त्रे क्रियाज्ञानप्रकाशकः विराट् तत्र समाख्यातो हिरण्यगर्भसंज्ञितः व्यापकः स्वप्नभावेषु नानाजन्तुप्रचालकः तयोर्भेदभावे यद्ब्रह्म स्वप्नात्मकं परं सूक्ष्ममायाप्रकाशस्त्वात् सूक्ष्मं तत्कथ्यते बुधैः पूर्ववत्त्वभावश्च विज्ञेयः सूक्ष्मगः परः शुद्धचित्तप्रभावेण साक्षात्कारं करोति सः अतः परं समाख्यं यद्ब्रह्म सुषुप्तिसंज्ञितं कथयामि महाप्रीत्या लोकानामुपकारकं बाह्यं जगन्मयं दक्ष वपुः सर्वत्र पठ्यते आन्तरं स्वप्नमित्युक्तं तयोर्योगे समात्मकं बाह्यान्तरैकभावाख्यं बाह्यान्तर्विवर्जितम् आनन्दकोशगं साम्यं कृतं भूतैर्गुणात्मकैः जागृत्यक्त्वा नरो यस्तु स्वप्नं गच्छति तत्र सः
तयोः सन्धिं समाश्रित्य सुषुप्तिर्जायते परा। तथा स्वप्नं परित्यज्य जागृतिं गच्छति स्वयं। तयोः सन्धिं समास्थाय तिष्ठति सा सुषुप्तिका। यत्र सुप्तो नरो दक्ष ज्ञानयुक्तो भवत्यसौ। न जानाति स्वकं चान्यं स्वप्नं नैव प्रपश्यति। सा सुषुप्तिः समाख्याता निद्रां संश्रित्य तिष्ठति। जागृति स्वप्नबोधं या करोति सा सुषुप्तिका। सा द्विधा मायया युक्ता प्राज्ञेश्वरस्वभावतः। भिन्नदेहधराणां तु प्रज्ञाख्या सा प्रकीर्तिता। विराङ्गरूपधरा नित्या सेश्वराख्या प्रकथते। ब्रह्मरूपा तयोर्योगे तत्त्वसंज्ञा यथा पुरा। अथ तुरीयरूपं ते कथयामि समासतः। नादरूपधरं भूतत्तन्मात्रा भेदमञ्जसा। त्रव्यस्था संश्रितं पूर्ण त्रिषु साक्षिवदुच्यते। तस्यानुभवमाहात्म्यं कथयामि हिताय ते। मया जागृन्मयं भुक्तं मया स्वप्नं विलोकितं। निद्रायां न मया किञ्चित् ज्ञातं वदति यः स वै। यदा जागर्ति विश्वस्थस्तदा द्वाभ्यां विवर्जितः। यदा स्वपिति सद्वाभ्यां हीनस्तिष्ठति निश्चितं। यदा सुषुप्तिसंस्थोऽयं तदा द्वाभ्यां विवर्जितः। एवं भेदप्रकारैः त्रवस्था संयुतो मतः। तस्य तत्त्वं प्रवक्ष्यामि वैश्वतेजसप्राज्ञगः। त्वपदाख्यः समाख्यातो नादरूपधरः प्रभुः। त्रिविराण्यमय एवासौ तदपदाख्यः प्रकीर्त्यते। तयोर्भेदभावे स तत्त्वरूपोऽस्मितामयः। अवस्थानां समायोगो नागस्तुरीयधारकः। सदैकभावसंयुक्तः सर्वत्रासौ विराजति। न बाह्यो नान्तरस्योऽहं नोभयात्मक उच्यते। अहमित्येव कोशात्मा स्मिताख्यः परमेश्वरः। अतः परं प्रवक्ष्यामि बिन्दुतत्त्वं सुसौख्यदं। पञ्चं ब्रह्मसंज्ञं तत् देहानां देहगं परं। त्रवस्थामयसंस्थं यत्त्वं पदस्थं प्रकथ्यते। तुरीयसंज्ञितं देहं तत्पदाख्यं प्रकीर्तितं। तयोर्भेदभावे यत्तत्त्वं योगमयं परं। चतुर्षु संस्थितं पूर्णं चतुर्भिवर्जितं सदा। एवं तत्त्वविचारेण शमदमपरायणः संकल्पान् सदा काम्यास्त्यक्त्वा योगमयो भवेत्। सर्वत्र ब्रह्मसंस्थं यत् पश्येत् नात्र संशयः। तत्त्वरूपधरं पूर्णं तत्त्वविचारतः सदा। अथान्यतत्त्वमार्गं ते कथयिष्यामि सर्वदम्। बिन्दुस्त्वं पदसंज्ञस्थः सोऽहं तत्पदगं मतं। तयोर्योगे प्रजानाथ बोधस्तत्त्वमयः स्मृतः। मनोवाणीविहीनत्वात् दृश्यते योगिना परः। बोधस्त्वं पदरूपश्च विबोधस्तत्त्वदात्मकः। तयोर्योगे स्वसंवेद्यं तत्त्वं वेदे प्रकीर्तितम्। असत्त्वं पदरूपं
पदस्थमुदच्यते तयोर्योगे समं ब्रह्म तत्त्वं योगप्रदं मतं समं त्वपदं संज्ञस्त्वमव्यक्तकं तत्पदस्थितं त्वयोर्योगे तथा तत्त्वं स्वानन्दाख्यं प्रकीर्तितं स्वानन्दस्त्वपदाख्यं पदाख्यश्च योगस्तदपदमुच्यते तयोर्योगे परं तत्त्वं पूर्णयोगमयं मतं सिद्धिस्त्वं पदगा प्रोक्ता बुद्धिस्त्वपदगा मता तयोर्योगे गणेशानस्तत्त्वरूपः प्रकथ्यते एवं नानामतैर्युक्ता वेदान्तार्थविचक्षणाः तत्त्वं वदन्ति दक्षत्वं जानीहि नात्र संशयः अनन्तभावसंयुक्तं त्वपदं विद्धि सर्वदा अकल्पितं तत्पदाख्यं तयोर्योगे परं भवेत् इदं सारं रहस्यं ते कथितं योगदं परं येन सर्वत्र योगं संपश्येत् ज्ञानचक्षुषा ओम तत्सदिति श्रीमदान्ते पुराणोपनिषदि श्रीमन्मौद्गले महापुराणे नवमे खण्डे योगचरिते मुद्गलदक्षसंवादे योगामृतार्थं शास्त्रे चित्तभूमिनिरोधेन तत्त्वविचारयोगो नाम 11 इति योगगीतासूपनिषत्सु सुगमासु 7मोऽध्यायः।